इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। सर्वोच्च न्यायालयेन नूतन अरावली क्षेत्र परिधि परिभाषायाः विषये स्वकीयः आदेशः स्थगितोऽस्ति। विशेषज्ञ समितेः प्रतिवेदनं याचितम्। सर्वकारश्च सर्वोच्च न्यायालयस्य निर्णयस्य स्वागतम् अकरोत्। उन्नाव बलात्कार प्रकरणे सर्वोच्च न्यायालयेन दिल्ली उच्च न्यायालयस्य आदेशः स्थगितः। येन सेंगर इत्यस्य आजीवनदण्डस्य स्थगनानुमतिः निरस्ता। रक्षा अधिग्रहण परिषदा सशस्त्र सेनायाः क्षमताभिवर्धनार्थं 79,000 कोटि रूप्यकाणां प्रस्तावना अनुमोदिता। उत्तर भारतस्य अनेकेषु भागेषु अग्रिमदिनेषु घनतः अतिघनात्मिका कुज्झघटिका भविष्यतीति ऋतुविज्ञान विभागस्य पूर्वानुमानमस्ति। ताइवानदेशः तस्य द्वीपं परितः चीनदेशस्य संयुक्त सैन्य अभ्यासस्य निन्दां कृतवान्। अपि च चतुरंग क्रीडायां कतरदेशस्य दोहानगरे 2025-तमवर्षस्य फीडे वर्ल्ड रैपिड चैम्पियनशिप इति क्रीडायां भारतस्य अर्जुन एरिगैसी तथा कोनेरू हम्पी इत्येतौ कांस्यपदकं प्राप्तवन्तौ। अथ वार्ताः विस्तरेण। सर्वोच्च न्यायालयेन नवम्बर मासस्य 20 दिनाङ्के पर्वतानाम् अरावली परिधि परिभाषायाः विषये प्रस्तुतः स्वकीयः आदेशः स्थगितोऽस्ति। मुख्य न्यायाधीशः सूर्यकान्तः, न्यायमूर्तिः JK माहेश्वरी अथ AG मसीह इत्येतेषां पीठेन अरावल्याः पर्वतत्वेन प्रदत्त परिभाषायाः परीक्षणार्थं नूतन विशेषज्ञ समित्याः निर्माणस्य आदेशो दत्तः। अद्य स्वस्य निर्णये सर्वोच्च न्यायालयः अवदत् यत् पूर्वानुमोदितासु परिभाषासु स्पष्टीकरणम् आवश्यकमस्तीति। न्यायालयेन केन्द्राय 4 राज्येभ्यश्च सूचना दत्ता, येन स्वप्रेरणया प्रकरणस्य विषये तेषां प्रतिक्रिया आगच्छेदिति। विषयेऽस्मिन् न्यायालयेन विचारणीय विषयत्वेन स्वयमेव संज्ञानं गृहीतमासीत्। केन्द्रीय पर्यावरण वन जलवायु परिवर्तन मंत्री भूपेन्द्र यादवः अरावली पर्वतमाला सम्बद्धं सर्वोच्च न्यायालयस्य निर्णयं स्वागतयोग्यं प्रत्यपादयत्। असौ प्रावोचत् यत् अरावली क्षेत्रे नूतन खननपट्टानां वितरण विषये पुरातन खननपट्टानां च नवीकरण विषये प्रतिबन्धः यथावदेव प्रवर्तयिष्यते। सर्वकारः अरावली पर्वतमालिकायाः संरक्षणार्थं पुनः स्थापनार्थं च सर्वसम्भवम् आवश्यकं सहयोगाचरणं करिष्यति। सर्वोच्च न्यायालयेन अद्य दिल्ली उच्च न्यायालयस्य सः आदेशः स्थगितः, यस्मिन् 17-2000 वर्षे उन्नाव बलात्कार प्रकरणे निष्कासितस्य भाजपेति दलनेतुः कुलदीप सिंह सेंगर इत्यस्य आजीवन कारादण्डं स्थगितमासीत्। मुख्य न्यायाधीशः सूर्यकान्त, न्यायमूर्ति JK माहेश्वरी, अगस्टिन जॉर्ज मासीहे इत्येतेषां नेतृत्वे न्यायपीठेन CBI इत्यस्य याचिकायाः विषये निर्णयः दत्तः। CBI इत्यस्य पक्षतः उपस्थितेन सॉलिसिटर जनरल तुषार मेहता इत्यनेन उच्च न्यायालयस्य आदेशं स्थगयितुं न्यायपीठः प्रार्थितः। न्यायपीठेनोक्तं यत् सः विषयस्य परीक्षणं करिष्यति, यतोहि विषयेऽस्मिन् विचारः आवश्यकः अस्तीति। DAC इति रक्षाधिग्रहण परिषदा भारतीय सशस्त्र बलानां क्षमता संवर्धनार्थं प्रायः 79,000 कोटि रूप्यकाणां रक्षा प्रस्तावाः स्वीकृताः सन्ति। एतद्विषये नवदिल्ल्याम् आयोजितस्य समुपवेशनस्य अध्यक्षता रक्षामन्त्रिणा राजनाथ सिंहेन विहिता, यत्र सैन्यबलत्रयस्यापि आवश्यकतार्थं एक्सेप्टेंस ऑफ नेसेसिटी इति अपरिहार्यावश्यकतार्थं स्वीकृतिः प्रदत्ता। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुवर्या अद्य झारखण्ड राज्यस्य जमशेदपुर नगरे राष्ट्रिय प्रौद्योगिकी संस्थानस्य 15तमं दीक्षान्त समारोहं सम्बोधितवती। राष्ट्रपतिः अवदत् यत् NIT इत्यादिभ्यः प्रतिष्ठित शिक्षा संस्थानेभ्यः शिक्षा प्रापणं कस्मैश्चिदपि छात्राय सम्मानभाजनं भवतीति। NIT जैसे प्रतिष्ठित संस्थान से शिक्षा प्राप्त करना अपने आप में एक उपलब्धि है। इस क्षेत्र में उपलब्ध प्रचुर प्राकृतिक संसाधन एवं सुप्रसिद्ध उद्यम
एनआईटी जमशेदपुर को और भी विशेष बनाते हैं। आपके पास अवसर है कि इस परिवेश का लाभ उठाते हुए अपने ज्ञान और कौशल का उपयोग देश तथा समाज के व्यापक हित में करें। अद्य पूर्वाह्ने राष्ट्रपतिः द्रौपदी मुर्मुः झारखण्ड राज्यस्य जमशेदपुर नगरस्य करण्डीह क्षेत्रस्य डिसोम जानेरथान इत्यत्र संथाली भाषायाः ओल चिकी लिप्याः शतवार्षिक उत्सवे भागम् अगृह्णात्। राष्ट्रपतिः परम्परागतरूपेण जहेर थान इत्यत्र पूजां करोति स्म। ध्यातव्यमस्ति यत् पण्डित रघुनाथ मुर्मुः ओल चिक्की लिप्याः जनकः इति गण्यते। तस्य प्रतिमायाः स्थापनेन सह राष्ट्रपतिः पुष्पमालां च अर्पितवती। राष्ट्रपतिः संविधानस्य संथाली भाषायाम् ओल चिक्की लिप्यां परिवर्तयितुं कृतप्रयासानां प्रशंसामपि अकरोत्। वाणिज्य उद्योग मन्त्री पीयूष गोयलः अद्य अवदत् यत् आगामि वर्षस्य जनवरी मासस्य प्रथम दिनांकात् भारतीयेभ्यः निर्याताय 100% ऑस्ट्रेलिया देशस्य शुल्करेखा शून्य शुल्करूपेण भविष्यतीति। सः अवदत् यत् एतेन श्रमप्रधान क्षेत्रेभ्यः नूतनानि अवसराणि उद्घाटयिष्यन्ते इति। भारतीय ऋतुविज्ञान विभागेन सञ्चेतितम् अस्ति यत् आगामि दिनद्वयं यावत् उत्तरभारतस्य कतिपय भागेषु सघन कुज्झघटिका आच्छादिता भविष्यति। पंजाब, हरियाणा, चण्डीगढ़, दिल्ली, उत्तरप्रदेश, बिहार, हिमाचल प्रदेश चेति राज्येषु दृश्यता शून्यतः 50 मीटर मितमेव भवितुमर्हति। ऋतुवैज्ञानिकानाम् अनुसारेण जनवरी प्रथमातः कुज्झघटिकायां शनैः न्यूनता आयास्यति इति संभावना वर्तते। तत्रैव पश्चिमीय विक्षोभस्य कारणेन पर्वतीय क्षेत्रेषु हिमपातः अपि सम्भविष्यति। आगामि नववर्ष समारोहं निध्याय दिल्ली यातायात रक्षि बलेन समस्तेऽपि राजधानी क्षेत्रे सुरक्षायाः यातायातस्य च नियमाः दृढतया पालनार्थं जनाः निर्दिष्टाः सन्ति। अत्रान्तरे यानानां तीव्रगति प्रसंगं रेड लाइट इति रक्तवर्णीय दीपकस्य उल्लंघनस्य प्रसंगं च सन्दृश्य पारे सहस्रम् ई चालान इति अर्थदण्ड प्रवर्तनमपि कृतमस्ति। आरक्षिबलेन जनाः अध्यर्थिताः सन्ति यत् ते मद्यादिकं निपीय वाहनानि नैव चालयेयुः, यातायात नियमानां पालनं कुर्युः, सुरक्षितपद्धत्या नववर्षोत्सवम् आमानयन्तु च। ताइवान देशः अद्य द्वीपस्य परितः चीनदेशस्य संयुक्तसैन्याभ्यासस्य निन्दाम् अकरोत्। अन्ताराष्ट्रिय मानदण्डान् अवहेल्य समीपस्थदेशान् प्रति भयजनयितुं सैन्यभीतिप्रयोजनं च चीनदेशः अकरोदिति सः उक्तवान्। चतुरंग क्रीडायां भारतस्य कृते गर्वस्य क्षणः वर्तते। कतरदेशस्य दोहानगरे ऐषमः फिडे वर्ल्ड रैपिड चेस चैंपियनशिप इति विश्वविजेत्री स्पर्धा आयोजिता, यत्र भारतस्य अर्जुन एरिगैसी, कोनेरू हम्पी चेति क्रमशः पुरुषवर्गे महिलावर्गे च कांस्यपदकं व्यजयताम्। पुरुषवर्गे नॉर्वे देशस्य मैग्नस कार्लसन इत्यनेन 0.5 मितैः अंकैः साकं विजयः अधिगतः। अपरत्र च महिलावर्गे अलेक्जेंड्रा गोरयाचकिना इत्यनया प्रथमं स्थानम् अधिगतम्। एषा प्रतियोगिता 13 चक्रेषु क्रीडिता आसीत्। प्रधानमन्त्रिणा नरेन्द्रमोदिना अर्जुन एरिगैसी, कोनेरू हम्पी चेति एतदुपलब्धिकृते स्वस्तिवचोभिः अभिनन्दनपूर्वकं वर्धापितौ। सोशल मीडिया इति सामाजिक सञ्जालीय सन्देशे प्रधानमन्त्री व्यालिखत् यत् उभाभ्यामपि क्रीडकाभ्यां निजसमर्पणेन कठिनपरिश्रमेण च देशस्य नाम प्रकाशितं कृतम्। साकमेव श्रीमोदिना तयोः उज्ज्वल भविष्यार्थमपि शुभकामनाः वितरिताः। प्रियाः श्रोतारः, अन्ते मुख्यवार्ताः पुनरेकवारम्। सर्वोच्च न्यायालयेन नूतनारावली क्षेत्रपरिधि परिभाषायाः विषये स्वकीयः आदेशः स्थगितोऽस्ति। उन्नाव बलात्कार प्रकरणे सर्वोच्च न्यायालयेन दिल्ली उच्च न्यायालयस्य आदेशः स्थगितः। रक्षा अधिग्रहण परिषदा सशस्त्र सेनायाः क्षमताभिवर्धनार्थं 79,000 कोटि रूप्यकाणां प्रस्तावना अनुमोदिता। उत्तर भारतस्य अनेकेषु भागेषु अग्रिमदिनेषु घनतः अतिघनात्मिका कुज्झघटिका भविष्यतीति ऋतुविज्ञान विभागस्य पूर्वानुमानमस्ति। ताइवान देशः तस्य द्वीपं परितः चीनदेशस्य संयुक्तसैन्याभ्यासस्य निन्दां कृतवान्। अपि च चतुरंग क्रीडायां कतर देशस्य दोहा नगरे 2025-तमवर्षस्य फिडे वर्ल्ड रैपिड चैंपियनशिप इति क्रीडायां भारतस्य अर्जुन एरिगैसी तथा कोनेरू हम्पी इत्येतौ कांस्यपदकं प्राप्तवन्तौ।